नारायणा अखिलगुरो भगवन्नमस्ते नारायणीयम् दशकम् अञ्च रामायणकथा सुग्रीवसख्यमुद नीदः सुग्रीवमैत्रीं तदनु हनुमता दुन्दुदेहेकायमुच्चैः चिप्त्वाङ्गुष्ठेन भूयो लुलुविदयुगपत् पत्रिणा सत्तसालान हत्वा सुग्रीवखादोऽत्यदम् अतुलबलम् बालिनम् व्याजवृत्या वर्षावेला मनैषीः विरकतरलिदः त्वम्मदङ्गाश्रमान्दे सुग्रीवेणानुजोक्त्या सभयमपि यथा व्यूहिता वाहिनी ताम् वृक्षाणाम् वीक्ष्य दिक्षु द्रुतमददयिता मार्गणायावनम्राम् सन्देशम् चाङ्गुलीयम् पवनसुदकरे प्रादिशो मोदशाली मार्गे मार्गे म मार्गे, मार्गे कविभिरपि भी तदा त्वत्प्रिया स प्रयासैः त्वद्धार्था कर्णनोद्यद् गुरुदुरुजव सम्पादि सम्पादि वाक्य रोतीर्नार्नोदिरन्तर्नगरि जनगजाम् वीच्य दत्वाङ्गुलीयम् प्रच्युद्योद्यानम् अक्षच्छबणरण षोडबन्धो दशास्यम् दृष्ट्वा पृष्ट्वा च चडिदि स हनुमान् मौलिरत्नम् ददौते तुम् सुग्रीवाङ्गदादि प्रबलकपि च मूचक्रविक्रान्तभूमि चक्रो विक्रम्यपारे जलदि निशिचरे तत्प्रोक्ताम् शत्रुवार्ताम् रगसि निशमयन् प्रार्थना प्रार्थ्यरोष प्रास्ताग्नेयास्रते जग त्रसदु लब्धवान् मध्यमार्गम् कीशैराशान्दरो बाहृद गिरिनिकरैः की सेदुमादाप्ययादो या दून्यामर्द्यदंष्टा नगशिखरि चालसस्रै चालस्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वम् समरभुवि परम् विक्रमम् शक्रजेत्रा वेघान्नागाश्रबद्धः पदगपदिगरुमारुथैर्मोचितो भूः सौमित्रीस्तोत्र स्तोत्रशक्ति प्रकृतिगलद सुवाद जानीद शैलग्राणात् प्राणानुपेदो व्यहृणदकुसृदि श्लाघिनम् मेघनादम् मायाक्षोभेचुवैभीषण वचनहृदस्तम्बन कुम्भकर्णम् सम्प्राप्तम् कम्बितोर्वितलम् अखिलचमो भक्षिणम् वेक्षिणोऽस्त्वम् गृह्णन् जम्बारि सम्प्रेषिदरदकवचौ रावणेनाभियुध्यन् ब्रह्माश्रेणास्य बिन्दन् गलतदिमफलामग्निशुद्धाम् प्रकृणन् देवश्रेणीव समरमृदैः अक्षदैरृच्चसङ्गैः संगैहि च सागम् निच नगरमगाः सप्रियपुष्पकेण प्रीतो दिव्याभिषेकैः आयुधसमधिकान्वल्सरान् पर्यरंसीः मैदिल्ल्याम् पापवाच शिव शिव किल ताम् गर्भिणीम् अभ्यहासि शत्रुघ्नेनार्धयित्वा लवणनिशिचरम् प्रार्थय शूद्रपाशम् तावद्वाल्मीकिगेहे हृदवसति रूपासूद सीतासुतौ ते बल्मीके हेतोत्सुतो गापित मधुरकृतेराज्ञया यज्ञवाडे सीतां त्वय्याप्तु कामे चिदिमविशदसौ त्वम् च कालातितोऽभूः हेतोः स्वयमदसरयूमग्ननिःशेषवृत्त्यैः साखं नाखं प्रयातो निजपदमखमोदेव वैकुण्डमाध्यम् सोऽयम् मर्त्यावतारः तव गनु नियतम् मर्त्यशिक्षार्तमेवम् विश्लेषार्तिर्णिरागस्त्यज्जनमपि भवेत् कामधर्मादिसत्या नो चेत् स्वात्मानुभूदे क्वनु तव मनसो चक्रपाणे सत्वं सत्त्वैगमूर्ते पवनपुरपदे व्यादुनु व्याधितापा हरे कृष्णा गुरुवायुरप्पा नारायणा नारायण नारायण अखिल गुरो भगवन्नमस्ते सर्वत्र गोविन्द नाम सङ्गीर्तनम् गोविन्दा